अथ सत्संग दीक्षा स्वामी नारायण साक्षादक्षर पुरुषोत्तमः सर्वेभ्यः परमां शान्तिम् आनन्दं सुखमर्पयेत्। देहोयं साधनं मुक्तेर्न भोगमात्र साधनं दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते। लौकिको व्यवहारस्तु देहनिर्वाहहेतुकः नैव स परमं लक्ष्यम् अस्य मनुष्यजन्मनः। नाशाय सर्वदोषाणां ब्रह्मस्थितेरवाप्तये कर्तुं भगवतो भक्तिम् अस्य देहस्य लम्भनम्। सर्वमिदं हि सत्सङ्गाल्लभ्यते निश्चितं जनैः। अतः सदैव सत्सङ्गः करणीयो मुमुक्षुभिः। सत्सङ्गः स्थापितस्तस्माद्दिव्योऽयं परब्रह्मणा स्वामिनारायणेनेह साक्षादेवावतीर्य च। सत्सङ्गस्यास्य विज्ञानं मुमुक्षूणां भवेदिति शास्त्रं सत्सङ्गदीक्षेति शुभाशयाद्विरच्यते। सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः। सत्यस्य च गुरोः सङ्गः सच्छास्त्राणां तथैव च। विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम्। कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः। दीक्षेति दृढसङ्कल्पः सश्रद्धं निश्चयोऽचलः। सम्यक् समर्पणं प्रीत्या निष्ठाव्रतं दृढाश्रयः। शास्त्रेऽस्मिन् ज्ञापिता स्पष्टम् आज्ञोपासनपद्धतिः। परमात्मपरब्रह्मसहजानन्ददर्शिता। सत्सङ्गाधिकृतः सर्वे सर्वे सुखाधिकारिणः। सर्वेर्हा ब्रह्मविद्यायां नार्यश्चैव नरास्तथा। नैव न्यूनाधिकत्वं स्यात् सत्सङ्गे लिङ्गभेदतः। स्वस्वमर्यादया सर्वे भक्त्या मुक्तिं समाप्नुयुः। सर्ववर्णगताः सर्वा नार्यः सर्वे नरास्तथा। सत्सङ्गे ब्रह्मविद्यायां मोक्षे सदाधिकारिणः। नन्यूनाधिकता कार्या वर्णाधारेण कर्हिचित् त्यक्त्वा स्ववर्णमानं च सेवा कार्यामिथः समैः। जात्या नैव महान् कोऽपि नैव न्यूनस्तथा यतः। जात्या क्लेशो न कर्तव्यः सुखं सत्सङ्गमाचरेत्। सर्वेऽधिकारिणो मोक्षे गृहिणस्त्यागिनोऽपि च। नन्यूनाधिकता तत्र सर्वे भक्ता यतः प्रभोः। स्वामिनारायणे नन्यदृढपरमभक्तये गृहीत्वा श्रयदीक्षाया मन्त्रं सत्सङ्गमाप्नुयात्। आश्रयदीक्षामन्त्रश्चैवं विधः। धन्योऽस्मि पूर्णकामोऽस्मि निष्पापो निर्भयः सुखी। अक्षरगुरुयोगेन स्वामिनारायणाश्रयात् आश्रयेत् सहजानन्दं हरिं ब्रह्माक्षरं तथा। गुणातीतं गुरुं प्रीत्या मुमुक्षुः स्वात्ममुक्तये। काष्ठजां द्विगुणां मालां कण्ठे सदैव धारयेत्। सत्सङ्गं हि समाश्रित्य सत्सङ्गनियमांस्तथा। गुरुं ब्रह्मस्वरूपं तु विना न सम्भवेद्भवे।
तत्त्वतो ब्रह्म विद्यायाः साक्षात्कारो हि जीवने नोत्तमो निर्विकल्पश्च निश्चयः परमात्मनः न स्वात्मब्रह्म भावोऽपि ब्रह्माक्षरं गुरुं विना नैवापि तत्त्वतो भक्तिः परमानन्दप्रापणम् नापि त्रिविधतापानां नाशो ब्रह्म गुरुं विना अतः समाश्रयेन्नित्यं प्रत्यक्षमक्षरं गुरुं सर्वसिद्धिकरं दिव्यं परमात्मानुभावकम् सर्वं दुर्व्यसनं त्याज्यं सर्वैः सत्सङ्गिभिः सदा अनेकरोगदुःखानां कारणं व्यसनं यतः सुराभङ्गातमालादि यद्यद्भवेद्धिमादकम् तद्भक्षयेत्पिबेन्नैव धूम्रपानमपि त्यजेत् परित्याज्यं सदा द्यूतं सर्वैः सर्वप्रकारकम् त्यक्तव्यो व्यभिचारश्च नारीभिः पुरुषैस्तथा मांसं मत्स्यं तथाण्डानि भक्षयेयुर्न कर्हि चित् पलाण्डुं लशुनं हिङ्गुन च सत्सङ्गिनो जनाः पातव्यं गालितं पेयं जलं दुग्धादिकं तथा खाद्यं पानमशुद्धं यद्गृह्णीयाद्वस्तु तन्न हि चौर्यं न कर्हि चित्कार्यं सत्सङ्गमाश्रितैर्जनैः धर्मार्थमपि नो कार्यं चोरकार्यं तु कर्हि चित् नैवान्यस्वामिकं ग्राह्यं तदनुज्ञां विना स्वयं पुष्पफलाद्यपि वस्तु सूक्ष्मचौर्यं तदुच्यते मनुष्याणां पशूनां वा मत्कुणादेश्च पक्षिणां केषाञ्चिज्जीवजन्तूनां हिंसाकार्या न कर्हि चित् अहिंसा परमो धर्मो हिंसा त्वधर्मरूपिणी श्रुतिस्मृत्यादिशास्त्रेषु स्फुटमेवं प्रकीर्तितम् यागार्थमप्यजादीनां निर्दोषाणां हि प्राणिनां हिंसनं नैव कर्तव्यं सत्सङ्गिभिः कदाचन यागादिके च कर्तव्ये सिद्धान्तं साम्प्रदायिकम् अनुसृत्य हि कर्तव्यं हिंसारहितमेव तत् मत्वापि यज्ञशेषं च वापि देवनिवेदितं मांसं कदापि भक्ष्यं न सत्सङ्गमाश्रितैर्जनैः कस्यापि ताडनं नैव करणीयं कदाचन अपशब्दापमानादिसूक्ष्महिंसापि नैव च सत्ता कीर्तिधनद्रव्यस्त्रीपुरुषादिकाप्तये मानेर्ष्याक्रोधतश्चापि हिंसां नैव समाचरेत् मनसा वचसा वापि कर्मणा हिंसने कृते तत्स्थितो दुःख्यते नूनं स्वामिनारायणो हरिः आत्मघातोऽपि हिंसैव न कार्योतः कदाचन पतनगलबन्धाद्यैर्विषभक्षादिभिस्तथा दुःखलज्जाभयक्रोधरोगाद्यापत्तिकारणात् धर्मार्थमपि कश्चिद्दिहन्यान्नस्वं न वा परम् तीर्थेऽपि नैव कर्तव्य आत्मघातो मुमुक्षुभिः नैवापि मोक्षपुण्याप्तिभावात्कार्यः स तत्र च भगवान् सर्वकर्तास्ति दयालुः सर्वरक्षकः स एव नाशकः सर्वसङ्कटानां सदा मम भगवान् कुरुते यद्धि हितार्थमेव तत्सदा
प्रारब्धं मे तदिच्छैव स एव तारको मम नूनं नङ्क्ष्यन्ति मे विघ्नाः पापदोषाश्च दुर्गुणाः नूनं प्राप्स्याम्यहं शान्तिमानन्दं परमं सुखम् यतो मां मिलितः साक्षादक्षरपुरुषोत्तमः निश्चयेन तरिष्यामि दुःखजातं हि तद्बलात् विचार्यैवं बलं रक्षेद्नाश्रितो निर्बलो भवेत् आनन्दितो भवेन्नित्यं भगवद्बलवैभवात् स्थीवनं मलमूत्रादिविसर्जनं स्थलेषु च शास्त्रलोकनिषिद्धेषु न कर्तव्यं कदाचन शुद्धिः सर्वविधा पाल्या बाह्या चाभ्यन्तरा सदा शुद्धिप्रियः प्रसीदेच्च शुद्धिमतिजने हरिः।